ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र कारकप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र एकादशः पाठः गतपाठः प्रवृत्तः। अस्मिन् एकादशे पाठे तत्र अस्माभिः गतिबुद्धिप्रत्यवसानार्थशब्दकर्मकर्मकाणामणिकर्तासणौ इति सूत्रस्य तत्र शब्दकर्मार्थात् धातोः आरभ्य उदाहरणानि दृष्टानि। तत्र वेदम् अध्यापयत् विधिम् इति। अत्र विधिः वेदं तत्र अधीतवान्। विधिः नाम तत्र ब्रह्म इति उच्यते। तत्र ण्यन्तावस्थायां सः विधिः कर्म सम्पद्यते इति तत्र पठितं। तदनन्तरम् अकर्मकधातोः उदाहरणं दृष्टम्। आसयत् सलिले पृथ्वीम् इति। पृथ्वी सलिले आस्ते इति अण्यन्तावस्थायां भवति। वाक्यम् अण्यन्तावस्थायां पृथ्वी इति कर्म सम्पद्यते। ततः यः समे श्रीहरिः गतिः, सः मम श्रीहरिः तत्र गतिः भवति इति तत्र सर्वैः अपि उदाहरणैः अन्वयः तत्र कृतः। तदनन्तरं तत्र वार्तिकम् अस्माभिः पठितं। नीवह्योर्न इति। नीवह्योः धातोः अण्यन्तावस्थायां यः कर्ता सः अण्यन्तावस्थायां कर्म न भवति इति तत्र अस्माभिः दृष्टम्। उदाहरणं तत्र दृष्टम्। उदाहरणञ्च तत्र अस्माभिः दृष्टं। नाययति वा हयति वा भारं भृत्येन इति। ततः नियन्तृकर्तृकस्य वहेरनिषेधः इति अग्रिमं वार्तिकं तत्र पठितं। वाहयति रथं वाहान् सूतः इति अस्य उदाहरणं दृष्टं। तदनन्तरं वार्तिकं पठितम्। आदिखाद्योर्न नाम अधभक्षणे खाद इति धातुः अपि खादनार्थे भक्षणार्थे यः भवति, तयोः अपि अण्यन्तावस्थायां यः कर्ता सः अण्यन्तावस्थायां कर्म न भवति। आदयति खादयति वान्नं बटुना इति। ततः भक्षेरहिंसार्थस्य न इति वार्तिकं पठितम्। अहिंसार्थकः यः भक्षधातुः तस्य अण्यन्तावस्थायां यः कर्ता सः ण्यन्तावस्थायां कर्म न भवति इति अस्य वार्तिकस्य उदाहरणं दृष्टम्। ततः तत्र अहिंसार्थस्य किम् इत्युक्तं। नाम यत्र तु भक्षधातुः अहिंसार्थे प्रयुक्तः न भवति तत्र तु एषः निषेधः न प्रवर्तते इति। तत्र जल्पयति भाषयति वा धर्मं पुत्रं देवदत्तः इति उदाहरणं दृष्टम्। ततः व्याख्यायां गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् अस्माभिः पठिताः। तत्र जल्पयति भाषयति वेति धर्ममिति शेषः पुत्रो धर्मं जल्पति भाषते वा
तं देवदत्तः प्रेरयति इत्यर्थः। गत्यर्थादिषु अनन्तर्भावाद्वचनं न च शब्दक्रियार्थत्वादेव सिद्धे वचनम् इदं व्यर्थम् इति वाच्यम्। अतः एव शब्दकर्माकर्मकाणाम् इत्यस्य शब्दः कर्मकारकं येषाम् इति अर्थात्। अन्यथा वेदम् अध्यापयद्विधिम् इति असिद्धेः। वार्तिके आदिना व्याहरतिवत् आदिनां संग्रहः व्याहरति वदति आदीनाम् एवं वदत्यादीनां संग्रहः। भाष्ये तु के पुनर्जल्पति प्रभृतयः जल्पति विलपति आभाषते इत्येव उक्तं परिगणनमित्येके उदाहरणमात्रप्रदर्शनमित्यन्ये इति एतावान् भागः एतावत्पर्यन्तः भागः व्याख्यायाः अपि अस्माभिः पठितः। अयम् एकादशः पाठः गतपाठः प्रवृत्तः। अधुना तावत् अस्माकं क्रमे प्रकरणस्यास्य 12 पाठः आरब्धो भवति। तत्र सर्वादौ वार्तिकम् अग्रिमम् अत्र यदुक्तं तद् अस्माभिः पठनीयं वर्तते। तत्र वार्तिकं भवति एवं दृशेश्च इति। तत्र वार्तिके 2 पदे दृशेः च एवं खलु। वार्तिकस्य अर्थः व्याख्यात्रा उच्यमानः वर्तते। दृशिरप्रेक्षणे अस्यापि अणौ यः कर्ता सः अणौ कर्म स्यात् इति वक्तव्यम् इत्यर्थः। एवं खलु। इति अस्य धातोः अर्थः भवति। समीचीनम्। ततः अग्रे दर्शयति इति नाम उदाहरणं नाम सूत्रस्य वार्तिकस्य अर्थः अस्माभिः दृष्टः। इदानीम् उदाहरणं द्रष्टव्यम्। दर्शयति इति मूले पश्यन्तु। दर्शयति हरिं भक्तान्। तत्र अर्चकः वा देवदत्तः वा यः कोऽपि अध्याहार्यः अथवा साधकः हरिं भक्तान् दर्शयति। तत्र हरिः नाम ईश्वरः। नाम तथा साधनया भक्तानपि साधनाभिमुखिनः कृत्वा हरेः दर्शनं कारयति इति भावः। समीचीनं। तर्हि तत्र भक्ताः हरिं पश्यन्ति इति अण्यन्तावस्थायां विद्यमानः प्रयोगः अथवा विद्यमानं वाक्यम्। अण्यन्तावस्थायां तत्र भक्ताः ये प्रयोज्यकर्तृरूपाः ते कर्मसंज्ञां प्राप्नुवन्ति भक्तान् इति। एवं खलु। गतिबुद्धिवृत्तिवधानार्थशब्दकर्मकाणां तत्र मध्ये कर्मकाणां मध्ये दृश धातुः नास्ति खलु। नाम
धातुर्नास्ति खलु। अतः इदं वाक्यम् इदं वार्तिकं पृथक्तया उक्तम्। समीचीनम्। अधुना अत्र कश्चन पूर्वपक्षः तस्य च सिद्धान्तोपस्थापनपरतया समाधानं कथयति। ननु दृशेर्बुद्धिविशेषात्मकत्वादेव सिद्धे, नाम दृशेः बुद्धिविशेषात्मकत्वादेव सिद्धे, किं सिद्धे, कर्मत्वे सिद्धे किमर्थम् इदं वचनम् इत्यतः, नाम इदं वचनं कुत उच्यते मानव। यतोहि दर्शनमपि बुद्धिविशेषात्मकत्वं भजते एवं खलु। अतः कथयति किं, सूत्रे इति मूले कथयति, सूत्रे ज्ञानसामान्यार्थानामेव ग्रहणम् एवं खलु। तत्र किमुदाहरणमासीत् भवन्तः स्मरन्ति यत्, यदि वेदार्थं स्वान् अभेदयत् इति, एवं खलु। न तादृशज्ञानसामान्यार्थापन्नाः अथवा ज्ञानार्थसामान्यापन्नाः अथवा ज्ञानसामान्यार्थपन्नाः धातवः एव तत्र सूत्रे विवक्षिताः। नैव गतिबुद्धि इति सूत्रे कथयति खलु, बुद्धिग्रहणेन ज्ञानसामान्यवाचिनां विदज्ञाने ज्ञा अवबोधने इत्यादीनामेव ग्रहणम् एवं खलु। न तु ज्ञानविशेषवाचिनां ग्रहणं न भवति इत्येतत् दृशेश्च इत्यनेन विज्ञायते इति। सम्यक्, दृशेश्च इत्यनेन इदं विज्ञायते। अन्यथा दृशेश्च इत्यस्य वैयर्थ्यप्रसङ्गात्, तर्हि दृशेश्च इति वार्तिकमेव कुतः आरब्धव्यम् एवं खलु। तत्र उक्तं खलु, वेदार्थम् अवेदयत्, नाम वेदार्थस्य ज्ञानं कारितवान् इति। वेदार्थः यः वर्तते सः दर्शनस्य विषयः नास्ति खलु। वेदार्थः नाम स्थूलवस्तु नास्ति खलु, बुद्धिगम्यः कश्चन विषयः वर्तते एवं खलु। दर्शनमपि बुद्धिगम्यः एव कश्चन विषयः, परन्तु तत्र ज्ञानसामान्यानामेव ग्रहणं कर्तव्यम्। अत्र तु ज्ञानसामान्यं न, परन्तु तत्र दर्शनविशेषस्य गमनम् अथवा दर्शनविशेषः अत्र अस्ति। नाम एकः सूक्ष्मः, नाम आकाररहितं यज्ञानं भवति तस्य वयं सम्प्राप्तिं कुर्मः बुद्ध्या। अत्र तु साक्षात् दर्शनेन, स्थूलभूतस्य पदार्थस्य दर्शनेन तस्य ज्ञानं वयं प्राप्नुमः। अयं भेदः वर्तते। सम्यक् उक्तम्। अन्यथा दृशेश्च इत्यस्य वैयर्थ्यप्रसङ्गः, अन्यथा इदं वार्तिकं व्यर्थं खलु स्यात्। अतः वार्तिकारम्भद्वारैव इदं ज्ञायते इत्युक्तं। तदेव मूले उक्तं खलु, सूत्रे ज्ञानसामान्यार्थानामेव ग्रहणं न तु तद्विशेषार्थानामित्यनेन ज्ञाप्यते इति खलु। दृशादयः धातवः ज्ञानविशेषवाचिनः, अपि च विविधज्ञाने ज्ञा अवबोधने इत्यादयः धातवः ज्ञानसामान्यार्थवाचिनः इति भेदः अस्ति। अयं भेदः अत्र ग्राह्यः यत्नेन। समीचीनं। तेनेति तस्य फलमपि वदन्नस्ति, नाम ज्ञापनेन, नाम एवं वार्तिकारम्भद्वारा
अयं सिद्धान्तः यः ज्ञाप्यते तेन ज्ञापनेन स्मारयति घ्रापयति वा देवदत्तेन इति व्याख्याता कथयति। स्मरति जिघ्रति इत्यादीनां मूले नोक्तं खलु तेन मूले उक्तं खलु तेन स्मरति जिघ्रति इत्यादीनां स्मारयति घ्रापयति वा देवदत्तेन कथयति। आदिनां प्रेक्षति इत्यादीनां सङ्ग्रहः कथयति। स्मारयति इति स्मरति प्रियां देवदत्तः उदाहरणम् अपि प्रस्तौति। प्रियां देवदत्तः स्मरति, जिघ्रति चन्दनं देवदत्तः तं यज्ञदत्तः प्रेरयति इत्यर्थः। यज्ञदत्तः तं प्रेरयति इति तत्र उच्यते। समीचीनं। ततः तत्र अयं विशेषः वर्तते, नाम यथा तत्र सामान्यस्य यः अर्थः भवति खलु धातोः, तादृशधातोः अपेक्षया अयमर्थः कश्चन विशिष्टः भवति। समीचीनम्। अतः भेदः अत्र वर्तते। स्मरणं यदा कर्तव्यं भवति तदापि काचित् आकृतिः बुद्धौ भवति, प्रियायाः वा अथवा कस्यचित् वस्तुविशेषस्य स्थानविशेषस्य वा। कञ्चन वस्तुं यदि किञ्चन वस्तु यदि कश्चन जिघ्रति तदापि वस्तु पुरतः भवति, एवं खलु। अथवा तत्तद्गन्धस्य आधारभूतः कश्चन निश्चयेन तत्र भवति, अन्यथा तस्य ज्ञानं न भवेत्। आम्, अस्य गन्धः एतादृशः वा एतादृशः वा इति भावः। इति अत्र भेदः अस्ति इत्युच्यते। अग्रे कथयति। शब्दायतेर्न इति कथयति। शब्दं करोति इत्यर्थे शब्दवैरकलहाभ्रकण्वमेघेभ्यः करणे इत्यादिना अग्रे पठिष्यते इदं सूत्रम्। इत्यादिना क्यङि, एवं खलु। अकृतसार्वधातुकयोर्दीर्घः इति दीर्घे सनाद्यन्ताधातवः इति धातुत्वे स्थिपानिर्देशोऽयं कः शब्दायतेः इति खलु। शब्दं करोति, शब्दायते, एवं प्रयोगः भवति। स च प्रयोगः अथवा सनाद्यन्तधातवः अस्माभिः अग्रे तिङन्तभागं यदा वयं पठिष्यामः तदा पठिष्यते। इदानीं वार्तिकस्य अस्य अर्थं कथयति व्याख्याता। किं कथयति। शब्दायेति, शब्दाय इति क्यङन्तधातोः, नाम क्यङ् इति प्रत्ययः अत्र अन्ते वर्तते। अतः तादृशात् अस्मात् धातोः अणौ कर्ता अणौ कर्म न, नाम क्यङन्तः यः धातुः वर्तते सनाद्यन्तः अथवा सनाद्यन्तः धातुः शब्दाय इति यः वर्तते, एवं खलु। तस्मात् अणौ यः कर्ता सः अणौ कर्म न, तस्य अणौ कर्मत्वं न भवति, कर्म न इति वक्तव्यम् इत्यर्थः, एवं खलु इति अत्र उच्यते। ततः इति तु सूत्रात्। इदानीं वार्तिकार्थः, इदम् उदाहरणं द्रष्टव्यं। शब्दायति देवदत्तेन इत्यस्ति खलु। तत्र अण्यन्तावस्थायां वाक्यं कथयति। किं पश्यतु। शब्दायते देवदत्तः इति। तं यज्ञदत्तः प्रेरयति इत्यर्थः।
यज्ञदत्तः तं प्रेरयति, एवं खलु। ततः अग्रे कथयति, तर्हि कथयति देवदत्तस्य कर्मत्वाभावात् प्रयोज्यकर्तृत्वमादाय तृतीयैव, यथा पूर्वमपि अस्माभिः केषुचित् उदाहरणेषु पठितं खलु। वाहयति, नाययति, भारं भृत्येन इत्यादिषु यथा तद्वत् अत्रापि प्रयोज्यकर्तृत्वम् आदाय तस्य अनुक्तत्वात् तृतीया विभक्तिः। अतः यज्ञदत्तः देवदत्तेन शब्दाययति, एवं खलु। शब्दाय एतस्मात् णिच् भवति, एवं खलु। धातोः अलोपः भवति, शब्दायि इति धातुः भवति अत्र। क्यङन्ताद् धातोः णिचि शब्दायि, तस्मात् लटि तपि शपि गुणे अयादेशे शब्दाययति, यकारद्वययुक्तं क्रियापदम् इदं सिद्धं भवति। शब्दाययति देवदत्तेन इति व्याख्याता कथयति। अत्र शब्दकर्मकत्वात् प्राप्तिरिति भ्रमं निरस्यति। न शब्दः कर्म अत्र भवेत्, एवं खलु। अतः कर्मत्वम् अत्र प्राप्तं भवति इति नास्ति इति एतादृशं एतादृशस्य भ्रमस्य निवारणं करोति इति भावः, एवं खलु। नाम अयं धातुः सकर्मकः नास्ति इति, तदेव देवदत्तस्य कर्मत्वाभावात् नैव किं कथयति अत्र कर्मकत्वात् प्राप्तिरिति भ्रमं निरस्यति। नाम सूत्रे उक्तं खलु गतिबुद्धिप्रत्यवसानार्थशब्दकर्म, तथा नास्ति। अत्र अकर्मकत्वात् प्राप्तिः वर्तते। कर्मणः ण्यन्तावस्थायां विद्यमानस्य कर्तुः कर्मत्वस्य प्राप्तिः अत्र कथम् अकर्मकत्वात् वर्तते, शब्दकर्मकत्वान् नास्ति। परन्तु शब्दायते नाम शब्दं करोति इति अर्थमादाय अस्माभिः ज्ञान्तः धातुः खलु अत्र साधितः। अतः अयं धातुः नामधातुः यः वर्तते सः अत्र अकर्मकः नैव, सः धातुः अत्र सकर्मकः स्यात् इति एवं भ्रमः जायते, परन्तु तथा नास्ति इति अत्र उच्यमानं वर्तते। तर्हि किं कथयति, धात्वर्थे इति मूले उक्तं पश्यन्तु। धात्वर्थसङ्गृहीतकर्मत्वेन अकर्मकत्वात् प्राप्तिः इति समीचीनं। तत्र अस्याः पङ्क्तेः अवगमनाय किञ्चित् अत्र अतिरिक्तः विषयः श्रोतव्यः अस्माभिः। तत्र सकर्मकाः अपि अकर्मकाः धातवः सम्पद्यन्ते इत्यत्र केचन नियमाः वर्तन्ते। तत्र भाष्यादीनां ग्रन्थानां सङ्कलनं कृत्वा ऋषीणाम् अथवा मुनित्रयस्य अभिप्रायं विज्ञाय श्रीमता भट्टोजिदीक्षितेन अष्टाध्यायी क्रममनुसृत्य शब्दकौस्तुभः इत्याख्यः ग्रन्थः रचितः। तत्रत्यानां कासाञ्चित् सिद्धान्त नाम यत्र विवादस्थलानि भवन्ति अथवा अतीव मुख्याः सिद्धान्ताः ये भवन्ति सर्वशास्त्रोपकारिणः अथवा यत्र स्पष्टता अधिका अपेक्षिता भवति तासां कारिकाणां नाम शब्दकौस्तुभग्रन्थस्य कारिकाणां सङ्कलनं कृत्वा
एकः ग्रन्थः रचितः, वैयाकरणभूषणसारः। तत्र तेन कौस्तुभस्य एका कारिका पठ्यते। सा कारिका एवम् अस्ति: धातोरर्थान्तरे वृत्ते धात्वर्थेनोपसंग्रहात् प्रसिद्धेरविवक्षातः कर्मणो कर्मिका क्रिया। एषा कारिका अत्र नास्ति, मूलेऽपि नोक्ता वर्तते, परन्तु अस्याः कारिकायाः द्वितीयपादस्य विषयः अत्र उक्तः वर्तते। धात्वर्थसङ्गृहीतकर्मत्वेन। कथं कारिकां पुनः वदामि। सा कारिका अत्र यदि अस्माभिः ईषत् चिन्त्यते तर्हि अत्रत्यः विचारः अपि नूनमेव स्पष्टतां याति। किञ्च तादृशाः विषयाः अस्माभिः तिङन्तेषु अपि पठिष्यन्ते, तेषां विषयाणामपि स्पष्टता भविष्यति। यद्यपि सा कारिका या मया अधुनैव उक्ता, धातोरर्थान्तरे वृत्तेः धात्वर्थेनोपसंग्रहात् प्रसिद्धेरविवक्षातः कर्मणो कर्मिका क्रिया इति। एवं खलु? यद्यपि तत्र एषा कारिका अस्माभिः पठिष्यते, अग्रे पठिष्यते, तिङन्तभागे पठिष्यते। तथापि अत्र ईषत् किञ्चित् विमर्शं कुर्मः। धातोरर्थान्तरे वृत्ते नाम कश्चन अकर्मकः धातुः धात्वन्तरे प्रयुज्यते यदि, तर्हि सः सकर्मकः जायते। अत्र अन्तिमः पादः अस्ति कर्मणः अकर्मिका क्रिया, नाम सकर्मकोऽपि धातुः अकर्मकः जायते। एवं सकर्मकाः अपि धातवः अकर्मकाः कथं भवन्ति, तत्र चत्वारः प्रकाराः अत्र कारिकायाम् उक्ताः वर्तन्ते। तत्र प्रथमः प्रकारः उक्तः धात्वर्थान्तरे वृत्ते। तत् नाम कश्चन धातुः यदा अन्यस्मिन् तत्र अर्थे प्रयुक्तः भवति, तदा सः अकर्मक, नाम कस्मिंश्चित् अर्थे अकर्मकः अस्ति चेदपि अर्थशक्तिवशात् अथवा अर्थान्तरे तस्य सकर्मकत्वं सम्पद्यते। यथा उदाहरणं वदामि, अपि च चत्वारः ये विषयाः अत्र उक्ताः वर्तन्ते अकर्मकाणां धातूनां सकर्मकत्वं कथं भवति, तान् विषयानपि कथयितुम् अहं यते। एकमेकम् उदाहरणं दातुं यतिष्ये। सर्वस्य उदाहरणं यदि स्मर्तुं नापि शक्तः तर्हि तं विषयं सद्यः अनपेक्षितत्वात् अग्रे गमिष्यामि। तत्र किमुक्तं? धातोरर्थान्तरे वृत्ते। यथा अयं प्रथमः प्रकारः अस्ति यत् अकर्मकाः अपि सकर्मकाः कथं ज्ञेयाः, न अकर्मकाः सकर्मकाः अपि अकर्मकाः जायन्ते, तत् कथम् इत्येतस्मिन् सन्दर्भे अयं प्रथमः विषयः। तत्र नदी वहति इत्यस्ति कश्चन धातुः। अयं वः धातुः अस्माभिः अत्रैव प्रकरणे श्रुतः, नीवह्योर्न इत्यत्र। नदी वहति इत्यत्र वः धातुः यः वर्तते सः अकर्मकः वर्तते। स एव धातुः भारं वहति इत्यत्र यदि प्रयुज्येत, भारवाहकः भारं वहति इति यदि कथयामि तर्हि सकर्मकः जायते। भारः एव तत्र कर्मरूपः वर्तते। नदी वहति इति वाक्यं श्रुत्वा तु कर्मणः तत्र योग्यतैव नास्ति। एवं खलु? अतः तत्र सकर्मकोऽपि धातुः अर्थान्तरे यदा प्रयुक्तः, अत्र तु स्यन्दना नाम जलस्यन्दनार्थे वहति इति अर्थः,
तत्र भारस्य वहनं कर्तव्यम्, उत्थापनीयः भारः। तादृशे अर्थे तस्य सकर्मकत्वं भवति। भारं मया किमुक्तम् आम् वस्तुतः अत्र किं प्रतिपाद्यमानमस्ति, सकर्मकाः अपि धातवः अकर्मकाः कथं जायन्ते इति अत्र कारिकया उच्यमानमस्ति। सत्यं सत्यं। तर्हि अत्र भारं वहति इति उदाहरणम् आदौ स्वीकर्तव्यं। यत् पश्यन्तु, भारं वहति इति सकर्मकः धातुः अत्र अस्ति, वह इति। नदी वहति इत्यत्र अर्थान्तरं तस्य वर्तते इति कृत्वा अकर्मकत्वं जायते, एवं खलु। ततः तत्र अग्रे किमुक्तं, धात्वर्थेन उपसङ्ग्रहात्, अस्य उदाहरणम् अत्र अस्ति। अस्मिन् विषये यद्यपि श्लोके द्वितीयस्थाने अस्ति, परन्तु वयं सर्वान्ते करिष्यामः। अग्रे उक्तं, प्रसिद्धेः केषाञ्चन धातूनां या क्रिया भवति तस्याः प्रसिद्धिर्जायते। प्रसिद्धिवशादपि कदाचित् सकर्मकाः धातवः अकर्मकाः सम्पद्यन्ते इत्यपि अस्ति। तस्य उदाहरणं सद्यः न स्मर्यते, भूषणसारे द्रष्टव्यम्। अविवक्षातः इत्यस्य वदामि, चतुर्थः यः प्रकारः अस्ति। द्वितीयः मया त्यक्तः अस्ति, यतोहि सः अत्र ग्रन्थे चर्चनीयः अस्ति, तद्विषये अत्रैव सर्वान्ते चर्चां करिष्यामि। तृतीयस्य उदाहरणमहं सद्यः विस्मरन्नस्मि, चतुर्थस्य उदाहरणं बुद्धौ अस्ति, अतः कथयामि। कदाचित् तृतीयस्य उदाहरणम् अग्रे व्याख्यादिषु आगच्छति चेत् स्मारयिष्यामि। अस्तु, तृतीयस्य तत्र उदाहरणं भवति किमुक्तं, तत्र अविवक्षातः। यथा देवदत्तः ओदनं पचति, सम्यक्। इदानीम् अत्र वक्तुः कर्मणः विवक्षैव नास्ति, वक्ता कर्म वक्तुमेव नेच्छति, सः साक्षात् कथयति देवदत्तः पचति तावदेव। अतः अविवक्षं नाम कर्मणः अविवक्षां कृत्वा अत्र पचति इति क्रिया अथवा पच इति धातुः यः, सः अकर्मकः सम्पन्नः इत्यपि कश्चन प्रकारः वर्तते। प्रसिद्धेः इति यद्मया उक्तं तत्र एवं भवति, नाम तृतीयः यः विषयः, तत्र यद्यपि सः धातुः तत्र सकर्मकः भवति, परन्तु कदाचित् प्रयोगप्रसिद्धिवशात् तस्य धातोः अकर्मकत्वं स्वीक्रियते इति अस्ति। उदाहरणं द्रष्टव्यम्, अग्रे आगमिष्यति, चिन्ता मास्तु। अविवक्षातः इत्यस्य तु मया उक्तं, यं कमपि एकं सकर्मकं धातुं स्वीकुर्वन्तु, तत्र कर्म न कथयन्तु, कर्मणः विवक्षां न कुर्वन्तु, तदा सः धातुः अकर्मकः इत्युच्यते, अविवक्षातः इत्युच्यते। चतुर्थः पादः कः, कर्मणो कर्मिका क्रिया, अर्थात् एभिः चतुर्भिः प्रकारैः कर्मणः अकर्मिका क्रिया, नाम सकर्मकक्रिया अपि अकर्मकक्रिया सम्पद्यते इत्युच्यते। एवं खलु इति अस्ति। अतः अयं कश्चन विशेषः अत्र। इदानीं द्वितीयः प्रकारः कारिकायां यः अत्र चर्च्यमानः वर्तते, तद्विषये पश्यामः। अपि च मया एतावता यद्विवरणमुक्तं तत् सरलतया उक्तम्, अत्र विस्तरेण चर्चा अग्रे भविष्यति इतोपि। परन्तु द्वितीयः घट्टः यः वर्तते, सः नाम सकर्मकोऽपि धातुः अकर्मकः कथं सम्पद्यते, तत्र चत्वारः प्रकाराः ये उक्ताः, तत्र द्वितीयः यः प्रकारः वर्तते धात्वर्थेन उपसङ्ग्रहात्, सः विषयः अधुना अस्माभिः अत्र द्रष्टव्यः वर्तते। पुस्तके प्रदत्तस्य उदाहरणस्य अवगमनात् प्राक् अथवा चर्चायाः प्राक् अहं तत्र एकम् उदाहरणमत्र उपस्थापयामि। देवदत्तः जीवति इति एकम् उदाहरणमस्ति। अत्र धातुः वर्तते, नाम क्रिया वर्तते जीवति।
तत्र धातुर्वर्तते जीव। समीचीनं। ततः तस्य अर्थः वर्तते जीवप्राणधारणे। प्राणानां धारणं प्राणधारणं कर्मणि षष्ठी वर्तते। प्राणानाम् इति। प्राणाः कर्मरूपाः। तर्हि जीवधातोः अर्थे कर्म अस्ति खलु। अतः जीवधातुः सकर्मकः भवेत् खलु। तर्हि कथमुच्यते जीवधातुः अकर्मकः वर्तते चेत् प्राणानां धारणं जीवनमिति सत्यं, तथापि अयं धातुः अकर्मकः भवति। कथं? धात्वर्थेन उपसङ्ग्रहात्। तत्र प्राणधारणम् इति जीवधातोः अर्थः भवति, एवं खलु। एवञ्च तत्र प्राणधारणात्मकं यत् कर्म भवति तद् वस्तुतः तत्र धात्वर्थे एव अन्तर्भूतं भवति। अतः जीवधातुः यः वर्तते सः धातुः अकर्मकः भवति इति। एवं खलु। अस्मिन् विषये विविधानि प्रमाणानि, भाष्यस्य च प्रमाणानि व्याख्यातारः अग्रे वक्ष्यन्ते। परन्तु अत्र एतेन साक्षात् उदाहरणं प्रदत्तम् अत्रत्यमेव। अहं तु सरलतया भिन्नम् उदाहरणमत्र यच्छन्नस्मि। नाम धातोः अर्थः यः भवति तस्मिन् अर्थे एव। धातोः अर्थः कः? फलं व्यापारश्च। व्यापारः नाम क्रिया। तस्मिन् एव कर्म नाम धात्वर्थे एव कर्म अन्तर्भूतं भवति। पृथक्तया अत्र कर्मणः सत्ता नास्ति। एवं खलु। धात्वर्थे एव कर्मणः अन्तर्भावात्, कर्मणः सङ्ग्रहात्, कर्मणः उपसङ्ग्रहात् सः धातुः अकर्मकः इत्युच्यते। यथा देवदत्तः ग्रामं गच्छति इत्यत्र तु कर्म पृथक् वर्तते। अतः गमनं करोति, गम् इति धातुः सकर्मः। अत्र जीवप्राणधारणे इत्युच्यते। तत्र तु गम्लु गतौ इति उच्यते। गतिः काचित् विवक्षिता भवति। अत्र तु जीवप्राणधारणे अत्र तु कर्मणः धात्वर्थे एव सङ्ग्रहः भवति, अथवा धात्वर्थे एव कर्मणः अन्तर्भावः भवति। तस्य पृथक्तया प्रयोगः वा अथवा वाक्ये वा सत्ता न दृश्यते। यथा देवदत्तः ग्रामं गच्छति इत्यादौ ग्रामादीनां पृथक्तया सत्ता दृश्यते। अथ एतादृशः कर्म एवं खलु। नाम धातोः यः अर्थभूतः यः कर्म, अर्थभूतं यत् कर्म सः तत्कर्म धातोः अर्थे एव विलयम् इव प्राप्नोति, अथवा धात्वर्थे एव तस्य अन्तर्भावः भवति। ततः बहिः निर्गन्तुमेव, नाम धात्वर्थात् बहिः निर्गन्तुमेव तत्कर्म न शक्नोति। अतः धात्वर्थे विद्यमानस्य कर्मणः अन्तर्भावात् सः धातुः कर्मयुक्तः सन्नपि अकर्मकः उच्यते इति कश्चन प्रकारः वर्तते। एवं खलु। अतः एतन्निदर्शनं पुरस्कृत्य भवन्तोऽधुना अग्रे अत्र अवगन्तुं यत्नं कुर्वन्तु। एवं खलु। एकवारं पुनः इतः पठामः। किम् उक्तं? शब्दकर्मकम् उत्पादनं शब्दाय इति ज्ञङन्तस्य धातोः अर्थः। एवं खलु। धातोः अर्थः आदौ ग्राह्यः। यदि अत्र उक्तः सिद्धान्तः ग्राह्यः तर्हि एवञ्च शब्दात्मकं कर्म धात्वर्थे अन्तर्भूतं
एवं खलु नाम शब्दात्मकं कर्म यद् वर्तते तद् धात्वर्थे अन्तर्भूतं भवति नाम तस्य अन्तर्भावः धात्वर्थे भवति यथा जीवति इति धातोः मया अत्र निदर्शनं दत्तं खलु तद्वदेव अत्रापि चिन्तयन्तु कथयति अतः शब्दाय इति क्यङन्तधातुरकर्मकः नाम अयं क्यङन्तः धातुः अकर्मको भवति इति भावः एवं खलु अग्रे कथयति धात्वर्थबहिर्भूतकर्मकत्वम् एव सकर्मकत्वम् इति सुप आत्मनः क्यच् इति सूत्रे भाष्ये प्रपञ्चितत्वात् भाष्यं प्रमाणमस्ति भोः अत्र धात्वर्थबहिर्भूतकर्मकत्वं नाम धातोः अर्थे तस्य कर्मणः अन्तर्भावः न स्यात् धातोः धात्वर्थबहिर्भूतकर्मकत्वम् एव सकर्मकत्वं भवति तथा गम् लु पच पच इत्यादीनां धातूनां यथा वर्तते अत्र तु तथा नास्ति अत्र तु धात्वर्थे एव कर्मणः अन्तर्भावः भवति अतः धात्वर्थेन उपसङ्ग्रहात् अयं धातुः अकर्मकः इत्युच्यते धात्वर्थबहिर्भूतकर्मकत्वं नाम धातोः अर्थात् बहिः तिष्ठेत यत् कर्म तादृशः धातुः एव सकर्मकः अवगन्तव्यः अन्यथा धात्वर्थे एव यदि कर्मणः अन्तर्भावः भवति तर्हि सः धातुः अकर्मकः इत्युच्यते एवं खलु अपि च वयं किन्निमित्तीकृत्य इदं पठन्तः स्मः तद् द्रष्टव्यं मूले सम्बन्धः क्व अस्ति अर्थात् शब्दायति देवदत्तेन इत्यत्र अण्यन्तावस्थायां यः कर्ता सः अण्यन्तावस्थायां कर्म गतिबुद्धि इत्यादिना सूत्रेण कमर्थं पुरस्कृत्य जायमानं वर्तते अथवा तस्य कर्मत्वं कमर्थं पुरस्कृत्य प्राप्यमाणं वर्तते अतः तत्र शब्दकर्मत्वं पुरस्कृत्य प्राप्यमाणं वर्तते इति न भ्रमितव्यं परन्तु अकर्मकत्वं पुरस्कृत्य प्राप्यमाणं वर्तते इत्येव तत्र वक्तव्यम् इति कथयति एवं खलु अतः अग्रे कथयति एवञ्च शब्दाययति सैनिकैः रिपून् सैनिकैः ढ्रलोपे रोरि ढ्रलोपे पूर्वस्य दीर्घुणः इति अस्ति अत्र क्व सैनिकैः रिपून् शब्दाययति सैनिकैः रिपून् इति कर्मप्रयुञ्जमानाः परास्ताः एवं खलु शब्दाययति सैनिकैः तत्र रिपुभिः एवं खलु भवेत् तर्हि अथवा शब्दाययति सैनिके उपरि किमुक्तं शब्दाययति देवदत्तेन एवं तत्र अतिरिक्तं रिपुसदृशं कर्म न प्रयुक्तम् एवं खलु तर्हि शब्दाययति सैनिकैः तर्हि ऋपवः ये वर्तन्ते इत्यत्र कथं नाम वाक्यस्वरूपं कथं स्यात् इति अवगन्तव्यं खलु सा स्पष्टता न कृतवान् नाम यथा शब्दाययति देवदत्तेन इत्यस्ति खलु तर्हि अत्र देवदत्तः यथा तत्र प्रयोज्यकर्तृरूपः तद्वत् अत्र सैनिकाः प्रयोज्यकर्तृरूपाः एवं खलु शब्दाययति सैनिकैः एवं खलु तर्हि तत्र रिपून् इति न भवति रिपूणां कर्मत्वं न भवति तर्हि कथं वाक्यं कथनीयं नाम सैनिकानां माध्यमेन रिपुषु शब्दं कारयति कः सेनापतिः इति किमपि अत्र कर्ता नाम प्रयोजककर्ता कश्चन अत्र अध्याहार्यः वा न वा अपि च स्पष्टतया कथयन्नपि अस्ति खलु इति कर्मप्रयुञ्जानाः परास्ताः अत्र एवं रीत्या कर्म प्रयोक्तुं न शक्यते इति कथयति अकर्मकः अयं धातुः अतः शब्दाययति सैनिकैः एतावदेव तत्र वक्तव्यम्
अथवा षष्ठी वा वक्तव्या शब्दाययति सैनिकैः रिपूणाम् इति वा कर्तव्यं नाम कर्म न सम्भवत्येव इति कथयति नाम दुष्टः प्रयोगः एषः इति उच्यते इति भावः एवं खलु इति एतावदुक्त्वा तर्हि अकर्मकत्वादत्र अण्यन्तावस्थायां विद्यमानस्य देवदत्तस्य अण्यन्तावस्थायां यत्कर्मत्वं प्राप्यमाणम् आसीत् गतिबुद्धि इत्यादिना सूत्रेण तस्य निषेधः शब्दायतेर्न इत्यनेन कृतः इति उच्यते एवं खलु ततः अग्रे कथयति ननु मासमास्ते देवदत्तः तं प्रेरयति मासम् आसयति देवदत्तं यज्ञदत्तः इति उभयोः वाक्ययोः भेदः अवगन्तव्यः एवं खलु मानवः मासमास्ते देवदत्तः अथवा देवदत्तः मासम् आस्ते तं प्रेरयति मासम् आसयति देवदत्तः नाम यज्ञदत्तः देवदत्तं मासम् आसयति नाम मासपर्यन्तकालं यावत् मासात्मककालं यावत् आसयति उपवेशयति इति भावः कथयति इत्यत्र देवदत्तस्य प्रयोज्यकर्तुः कर्मत्वं न स्यात् शङ्क्यमानमस्ति कर्मत्वं न स्यात् कुतः आसधातोः गत्यादिषु अनन्तर्भावात् एवं खलु आसधातुः यः अस्ति सः तु गत्यादिषु नान्तर्भवति परन्तु शङ्का जायते कुतो न भवति भोः भवत्येव खलु तत्र धातुः अकर्मकः खलु मानव अत एव आसयति सलिले पृथ्वीम् इति उदाहरणमुक्तं खलु अतः किम् अत्र विपरीतं कथयन्नस्ति भवान् एवं बुद्धौ जायते मानव एवं खलु तदेव कथयति आसधातोः गत्यादिषु अनन्तर्भावात् कथयति न च अकर्मकत्वात् तदन्तर्भावः इति वाच्यम् अकर्मकत्वात् तस्य अन्तर्भावः गतिबुद्ध्यासूत्रे स्यात् अतः यथा आसयति सलिले पृथिवीम् इति यथा तद्वत् आसयति देवदत्तं मासम् इति वा स्यात् एवं खलु कथयति इति वाच्यं न इति न च वाच्यं कुतः न वाच्यम् अकर्मकधातुभिर्योगे देशः कालः भावो गन्तव्योद्वा इति उक्तं खलु पूर्वम् इति गन्तव्योद्वा च कर्मसंज्ञकवाच्यम् इति पूर्वं वार्तिकं पठितं खलु कथयति इति मासस्य कर्मतया आसेरकर्मकत्वासम्भवा मास इति यद्वर्तते तस्य कर्मकत्वं वर्तते वाक्ये मानव आसेः अकर्मकत्व असम्भवः तर्हि आस् धातुः यः वर्तते तस्य अकर्मकत्वं कथं वा स्थितं तत्र वार्तिकबलात् यद्वार्तिकं पूर्वं पठितमस्मात् अकर्मकधातुभिर्योगे देशः कालः भावः गन्तव्यः अध्वा वा कर्मसंज्ञक नैव वा इति नास्ति अध्वा गन्तव्योध्वा च कर्मसंज्ञक इति वाच्यम् इत्युक्तं खलु अतः एवं खलु अत्र भवितुमर्हति इति वा न वा न एवं खलु अत्र भवति कर्मत्वम् अत्र आस् धातोः अत्र कर्मत्वं जायमानमस्ति आम् सलिले आसयति पृथ्वीम् इत्यत्र तु आस् धातुः सकर्मकत्वं न भजते यतोहि तत्र अकर्मकधातुभिर्योगे इत्यादि वार्तिकस्य उपस्थितिः नास्ति तस्य प्रसङ्गः तत्र नास्ति अतः एवं किल कथयति अग्रे कथयति न च अकर्मकत्वात् तदन्तर्भाव इति वाच्यं वा न वा नाम
क्षन्तव्यः अत्र न अग्रे पठितं खलु अस्माभिः अकर्मकधातुविनियोगे इति मासस्य कर्मकतया आसेरकर्मकत्वा सम्भवात् इति। अस्तु अग्रे अग्रे आगच्छामः। किञ्च ओदनकर्मणः इति एकापत्तिः एतावत् पर्यन्तं। किञ्च इत्यतः पूर्वं एका समस्या उक्ता, अपरा समस्या पठ्यता। किञ्च ओदनादिकर्मणः अविवक्षायां देवदत्तः पचति पाचयति देवदत्तेन यज्ञदत्तः इत्यत्र प्रयोज्यकर्तुः देवदत्तस्य कर्मत्वं स्यात् वा न वा? पश्यन्तु, मया तत्र चतुर्थः प्रकारः उक्तः आसीत् खलु कारिकानुसारम्। अविवक्षातः धातोरर्थान्तरे वृत्तेति एकं कारणं, धात्वर्थेनोपसङ्ग्रहात् इति द्वितीयं कारणं, प्रसिद्धेः इति तृतीयं कारणम्, अविवक्षातः इति चतुर्थं कारणं। प्रसिद्धेः उदाहरणस्य अत्रापि चर्चा नास्ति, सद्यः मयापि न स्मृतमिति कृत्वा त्यक्तम्। अविवक्षातः इति तु उक्तमेव। किमुक्तं? देवदत्तः ओदनं पचति। तत्र ओदनमिति कर्मणः विवक्षा नास्ति, देवदत्तः पचति इति उच्यते यदि, तर्हि सकर्मकः पचधातुः अपि तत्र अकर्मकः सम्पद्यते इति भावः। एवं खलु इत्यस्ति। ततः कथयति अग्रे। तथा चेत् देवदत्तः पचति इत्यत्र इदानीं पचधातुः अकर्मकः, कुतः? अविवक्षा क्रियमाणा अस्ति। कस्य? कर्मणः। कथयति? पाचयति देवदत्तेन यज्ञदत्तः इत्यत्र प्रयोज्यकर्तुः देवदत्तस्य कर्मत्वं स्यात्। कुतः कर्मत्वं स्यात्? तदानीं पचेरकर्मकत्वेन गत्यादिषु अन्तर्भावः। अकर्मकः अस्ति, अतः अकर्मकविषयस्तु गत्यादिषु पठितः एव खलु। गत्यर्थः कर्मक, गतिबुद्धिप्रत्यवसानार्थशब्दकर्मा कर्मकाणामणि शब्दकर्मा कर्मकाणां अकर्मकाणां क्षन्तव्यः। मध्ये गत्यर्थः कर्मक इति उक्तं, तत् सूत्रान्तरं जिह्वायाम् आगतं। तन्न गतिबुद्धिः इत्येव तत्र अकर्मक इत्युक्तं खलु। अत्र पचधातोः अविवक्षा क्रियते कर्मणः, अतः अविवक्षातः अस्य अकर्मकत्वं वर्तते। एवं खलु कथयति? अकर्मकत्वेन गत्यादिषु अन्तर्भावात्, नाम गत्यादिषु तस्य अन्तर्भावो न भवति इति इत्यतः आह येषाम् इति किमुक्तं? मूले पश्यन्तु, सिद्धान्तः अवलोकनीयः। येषां देशकालादिभिन्नं कर्म न सम्भवति ते अत्र अकर्मकाः। एवं खलु। नाम अत्र तादृशाः एव अकर्मकाः अत्र के धातवः ग्राह्याः? के? गतिबुद्धिः इत्यादि सूत्रे। येषां देशकालादिभिन्नं कर्म न सम्भवति। एवं खलु। तादृशाः एव अत्र अकर्मकत्वेन ग्राह्याः, न तु अविवक्षितकर्माणोऽपि। अविवक्षितकर्माणः अत्र कर्मत्वेन न ग्राह्याः। देशकालादिभिन्नं कर्म न सम्भवति येषाम्। एवं खलु। यतोहि यथा आस् धातुः एतमेव स्वीकुर्वन्तु, तस्य तदेव अकर्मकधातुभिर्योगे देशः कालः इत्यादिना वार्तिकेन एव कर्मत्वं भवति, अन्यथा कर्मत्वं भवति वा? न सुतरां भवति। अतः तादृशः धातुः एव अत्र सकर्मकत्वेन ग्राह्यः। यथा तु अविवक्षितकर्मा धातुः वर्तते, यथा देवदत्तः पचति इत्यत्र ओदनम् इत्यस्य कर्मणः विवक्षा न क्रियते, अतः अविवक्षया तदुच्यते। तादृश अविवक्षितकर्माणः तु अत्र नैव गृह्यन्ते इति भावः। समीचीनम्। अतः तत्र पाचयति देवदत्तेन यज्ञदत्तः इत्यादिषु कर्मत्वं नैव शङ्कनीयम् इति भावः। व्याख्याता कथयति इदञ्च प्रकृतसूत्रे भाष्यकैयटयोः स्पष्टं। नाम इति दीक्षितेन अपि स्वपक्षात् इदं नोच्यमानं वर्तते। अत्र सूत्रे सुभाष्ये अपि वर्तते, कैयटेनापि इदं व्याख्यातं वर्तते। कथयति अग्रे येन तेन
मासमासयति देवदत्तम् इत्यादौ कर्मत्वं भवत्येव। देवदत्तेन पाचयति इत्यादौ तु न। तत्र तु प्रयोज्यकर्तृत्वात् तृतीयैव भवति। कर्तृकर्णयोस्तृतीया इत्यनेन कर्तुः अनुक्तत्वात् इति भावः। एवं खलु। अतः मासमासयति देवदत्तम् इत्यत्र तु कर्मत्वं दुर्वारमेव भवत्येव। पाचयति इत्यस्य अविवक्षितकर्मत्वं पुरस्कृत्य अकर्मकः अयं धातुः इति कृत्वा प्रयोज्यकर्तुः कर्मत्वं वक्तुं न शक्यते। यतोहि अविवक्षितकर्माणः अविवक्षितं कर्म येषां धातूनां तादृशः अविवक्षितकर्माणः धातवः अत्र न विवक्षिताः इति भावः। समीचीनम् इति अस्ति कश्चन विशेषः अत्रत्यः। समीचीनम्। ततः एतत् गतिबुद्धि इत्यादि सूत्रस्थः सर्वोऽपि विशेषः सम्पन्नः। अधुना तावत् वयम् अग्रिमं सूत्रम् अत्र पठामः। अग्रिमं सूत्रं च भवति इत्थम्। हृक्रोरन्यतरस्याम् इति सूत्रस्य पदच्छेदः द्रष्टव्यः। हृक्रोः इति षष्ठी विभक्तेः द्विवचनान्तं पदं भवति। अन्यतरस्याम् इति विभक्तिप्रतिरूपकम् अव्ययं भवति। हृच कृच अथवा पुल्लिङ्गतया वक्तव्यमिति तर्हि यथा पितृपिता इति भवति खलु तद्वत् हृ हा कृ का हृच क्रा क्षन्तव्यः हा च क्रा च तयोः अथवा हा च का च हकरौ नैव हा च का च हृकरौ तयोः हृक्रोः इतरेतरयोगद्वन्द्वसमासः अत्र वर्तते। तदेव व्याख्याता कथयन्नस्ति। हा च का च हृकरौ तयोः इति विग्रहः हारयति कारयति वेति इत्युच्यते। हारयति कारयति वा उदाहरणं हारयति कारयति वा भृत्यं भृत्येन वा कटः अत्र विकल्पेन भवति। व्याख्याता कथयति हरति करोति वा कटं भृत्यः नाम वाक्यद्वयं भवति अत्र। भृत्यः कटं हरति भृत्यः कटं करोति तं प्रेरयति इत्यर्थः। अतः अण्यन्तावस्थायां विद्यमानः यः भृत्यः कर्ता सः अण्यन्तावस्थायां प्रयोज्यकर्ता भवति किञ्च कर्मत्वं तस्य भवति इति भावः। अतः परन्तु तस्य कर्मत्वं विकल्पेन भवति पक्षे प्रयोज्यकर्तृत्वात् तृतीया विभक्तिरपि भवति इति भावः। तदेव कथयन्नस्ति व्याख्याता अत्र प्रयोज्यकर्तुः भृत्यस्य कर्मत्वविकल्पः तस्य कर्मत्वविकल्पो भवति इति भावः। अग्रे कथयति हृक्रोः गत्यर्थादिषु अनन्तर्भावात् अप्राप्ते विभाषा इयम्। एवं खलु नाम गत्यर्थादिषु अस्य अन्तर्भावः नासीत् अतः अप्राप्ते सति एषा विभाषा अत्र आरभ्यते इति भावः। एवं खलु कथयति हृक्रोः अर्थान्तरे तु प्राप्तविभाषा। यदि अर्थान्तरं भवति तर्हि तु प्राप्तविभाषा एषा भवति। हृक्रोः किमुक्तं हृक्रोः गत्यर्थादिषु अनन्तर्भावः नाम तेषां तत्र अनन्तर्भावः न भवति इति कृत्वा यदि नैव हृक्रोः गत्यर्थादिषु अनयोः ह्रियहरणे कृञकरणे इति उच्यते खलु। अतः गतिबुद्धि इत्यादिसूत्रे ये अर्थाः परिगणिताः तत्र अन्तर्भावः न भवति अतः अप्राप्ते विभाषायं कथयति हृक्रोः अर्थान्तरे तु प्राप्तविभाषा
इत्युच्यते। अत्र इतोपि किञ्चित् उदाहरणानि प्रदाय कथयन् अस्ति अनयोः धातोः विषये विशेषं तं विशेषं वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। एवञ्च कारकप्रकरणस्यास्य अस्माकं क्रमे 12 एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।